दंष्ट्रं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः
शूर्पकर्णो निबिडमस्तकः स्तम्भकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटी सूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तीक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणभूषाढ्य सर्वशोभासमन्वितः
హాయ్ ఫ్రెండ్స్, మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, ఒక లైక్ కొట్టండి. మంచి మంచి వీడియోలు పెడతాం, చూస్తూ ఎంజాయ్ చేయండి. థ్యాంక్ యూ.